ॐ अथ श्रीदक्षिणकालिकाकवचम्। कैलासशिखरारूढं भैरवं चन्द्रशेखरं वक्षस्थले समासीना भैरवी परिपृच्छति। भैरव्युवाच देवेश परमेशान लोकानुग्रहकारकः कवचं सूचितं पूर्वं किमर्थं न प्रकाशितं। यदि मे महती प्रीतिः तवास्ति कुलभैरव कवचं कालिका देव्याः कथय स्वानुकम्पया। भैरवोवाच अप्रकाश्यमिदं देवी नरलोके विशेषतः लक्षवारं वारितासि स्त्रीस्वभावाद्धिपृच्छसि। भैरव्युवाच सेवका बहवो नाथ कुलधर्मपरायणाः यतस्ते त्यक्तजीवाशा शवोपरिचितोपरि। तेषां प्रयोगसिद्ध्यर्थं स्वरक्षार्थविशेषतः पृच्छामि बहुशो देव कथय स्वदयानिधे। भैरवोवाच कथयामि शृणु प्राज्ञे कालिका कवचं परं गोपनीयं पशोरग्रे स्वयोनिमपरे यथा। अथ विनियोगः। अस्य श्रीदक्षिणकालिकाकवचस्य भैरव ऋषिः, उष्णिक् छन्दः, अद्वैतरूपिणी श्रीदक्षिणकालिका देवता, ह्रीं बीजं, हूं शाक्तिः, क्रीं कीलकं, सर्वार्थसाधनपुरस्सरमन्त्रसिद्धौ विनियोगः। अथ कवचम्। सहस्रारे महापद्मे कर्पूरधवलो गुरुः वामोरुस्थिततच्छक्तिः सदा सर्वत्र रक्षतु। परमेशः पुरः पातु परापरगुरुस्तथा परमेष्ठी गुरुः पातु दिव्यसिद्धिश्च मानवः। महादेवी सदा पातु महादेवः सदावतु त्रिपुरो भैरवः दिव्य रूपधरः सदा। ब्रह्मानन्दः सदा पातु पूर्णदेवः सदावतु चलश्चित्तः सदा पातु पातु चेलाञ्चलश्च पातु मां। कुमारः क्रोधनश्चैव वरदस्मरदीपनः माया मायावती चैव सिद्धौघाः पातु सर्वदा। विमलो कुशलश्चैव बीजदेवः सुधारकः मीनो गोरक्षकश्चैव भोजदेवः प्रजापतिः। मूलदेवो रतिदेवो विघ्नेश्वरहुताशानः सन्तोषः समयानन्दः पातु मां मनवा सदा। सन्तोषः समयानन्दः पातु मां मनवा सदा। सर्वेऽप्यानन्दनाथान्तः अम्बान्तां मातरः क्रमात् गणनाथः सदा पातु भैरवः पातु मां सदा। बटुको नः सदा पातु दुर्गा मां परिरक्षतु शिरसः पादपर्यन्तं पातु मां घोरदक्षिणा। तथा शिरसि मां काली यदि मूले च रक्षतु सम्पूर्णविद्यया देवी सदा सर्वत्र रक्षतु। क्रीं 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 वदने पातु हृदि हूं हूं सदावतु ह्नीं ह्नीं पातु सदा घोर दक्षिणे कालिके हृदि। क्रीं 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 पातु मे पूर्वे हूं हूं दक्षे सदावतु ह्नीं ह्नीं मां पश्चिमे पातु हूं हूं पातु सदोत्तरे। पृष्ठे पातु सदा स्वाहा मूला सर्वत्र रक्षतु। षडङ्गे युवती पातु षडङ्गेषु सदैव मां। मन्त्रराजः सदा पातु ऊर्ध्वाधो दिग्विदिक् स्थितः। चक्रराजे स्थिताश्चापि देवताः परिपान्तु माम्। उग्रा उग्रप्रभा दीप्ता पातु पूर्वे त्रिकोणके। नीलाघनावलाका च तथा परत्रिकोणके। मात्रा मुद्रा मिता चैव तथा मध्यत्रिकोणके। काली कपालिनी कुल्ला कुरुकुल्ला विरोधिनी। बहिः षट्कोणके पान्तु विप्रचित्ता तथा प्रिये। सर्वाश्यामाः खड्गधरा वामहस्तेन तर्जनीः। ब्राह्मी पूर्वदले पातु नारायणि तथाग्निके। माहेश्वरी दक्षदले चामुण्डा रक्षसेऽवतु। कौमारी पश्चिचे पातु वायव्ये चापराजिता। वाराही चोत्तरे पातु नारासिंही शिवेऽवतु। ऐं ह्रीं असिताङ्गपूर्वभैरवः परिरक्षतु। ऐं ह्रीं रुरुश्चाजिनकोणे। ऐं ह्रीं चण्डस्तु दक्षिणे। ऐं ह्रीं क्रोधो नैऋतेऽव्यात्। ऐं ह्रीं उन्मत्तकस्तथा पश्चिमे पातु। ऐं ह्रीं मा कपाली वायुकोणके। ऐं ह्रीं भीषणाख्यश्च उत्तरेऽवतु भैरवः। ऐं ह्रीं संहार ऐशान्यां मातॄणाम् अङ्क्या शिवः। ऐं हेतुको वटुकः पूर्वदले पातु सदैव माम्। ऐं त्रिपुरान्तको वटुकः आग्नेय्यां सर्वदावतु। ऐं वह्निवेतालो वटुको दक्षिणे मामा सदावतु। ऐं अग्निजिह्ववटुकोऽव्यात् नैऋत्यां पश्चिमे तथा। ऐं कालवटुकः पातु ऐं करालवटुकस्तथा। वायव्यां ऐं एकः पातु उत्तरे वटुकोऽवतु। ऐं भीमवटुकः पातु ऐशान्यां दिशि मां सदा। ऐं ह्रीं ह्रीं हूं फट् स्वाहान्ताश्चतुष्षष्टि। ऐं ह्रीं ह्रीं हूं फट् स्वाहान्ताश्चतुष्षष्टि च मातरः। ऊर्ध्वाधो दक्षवामागे पृष्ठदेशे तु पातु माम्। ऐं हूं सिंहव्याघ्रमुखी पूर्वे मां परिरक्षतु। ऐं कां कीं सर्पमुखी अग्निकोणे सदावतु। ऐं मां मां मृगमेषमुखी दक्षिणे मां सदावतु। ऐं चौं चौं गजराजमुखी नैऋत्यां मां सदावतु। ऐं में में विडालमुखी पश्चिमे पातु मां सदा। ऐं खों खों क्रोष्टुमुखी वायुकोणे सदावतु। ऐं हां हां ह्रस्वदीर्घमुखी लम्बोदरमहोदरी पातु मामुत्तरे कोणे। ऐं ह्रीं ह्रीं शिवकोणके। ह्रस्वजङ्घतालजङ्घप्रलम्भौष्टी सदावतु। एताश्मशानवासिन्यौ भीषणा विकृताननाः पातु मां सर्वदा देव्यः साधकाभीष्टपूरिकाः। इन्द्रो मां पूर्वतो रक्षेत् आग्नेयामग्निदेवता। दक्षे यमः सदा पातु नैऋत्यां नैऋतिश्च मां। वरुणोऽवतु मां पश्चात् वायुर्मां वायवेऽवतु। कुबेरश्चोत्तरे पायात् ऐशान्यां तु सदा शिवः। ऊर्ध्वब्रह्मा सदा पातु। अधश्चानन्तदेवता पूर्वादिदिक्स्थिताः पान्तु वज्राद्याश्चायुधाश्च मां कालिका पातु शिरसि हृदये कालिकावतु आधारे कालिका पातु पादयोः कालिकावतु दिक्षु मा कालिका पातु विदिक्षु कालिकावतु ऊर्ध्वमे कालिका पातु अधश्च कालिकावतु चर्मासूडमांसमेदास्थि मज्जा शुक्राणि मेवतु इन्द्रियाणि मनश्चैव देहं सिद्धिं च मेवतु आकेशात् पादपर्यन्तं कालिका मे सदावतु वियति कालिका पातु पथिना कालिकावतु शयने कालिका पातु सर्वकार्येषु कालिका पुत्रान् मे कालिका पातु धनं मे पातु कालिका यत्र मे संशयाविष्टाः तानश्यन्तु शिवाज्ञया। इतीदं कवचं देवी ब्रह्मलोकेऽपि दुर्लभं तव प्रीत्या मया ख्यातं गोपनीयं स्वयोनिवत्। तव नाम्नि स्मृते देवी सर्वज्ञं च फलं लभेत् सर्वपापः क्षयं यान्ति वाञ्छा सर्वत्र सिद्ध्यति। नाम्ना शतगुणं स्तोत्रं ध्यानं तस्मात् शताधिकं तस्मात् शताधिको मन्त्रः कवचं तच्छताधिकं। शुचिः समाहितो भूत्वा भक्तिं श्रद्धा समन्वितः संस्थाप्य वामभागे तु शक्तितं स्वामिपरायणं रक्तवस्त्रपरिखानां शिवमन्त्रधरां शुभां या शक्तिः सा महादेवी हररूपश्च साधकः। अन्योन्यचिन्तयेद्देवी देवत्वम् उपजायते। शक्तियुक्तो यजेद्देवीं चक्रे वा मनसापि वा भोगैश्च मधुपर्काद्यैस्ताम्बूलैश्च सुवासितैः। ततस्तु कवचं दिव्यं पठदेकमनाः प्रिये तस्य सर्वार्थसिद्ध्यस्य अन्नात्र कार्या विचारणा। इदं रहस्यं परमं परं स्वस्त्ययनं महत या सकृत्तु पठद्देवी कवचं देवदुर्लभं सर्वयज्ञफलं तस्य भवेदेव न संशयः। सङ्ग्रामे च जयेच्छत्रून् मातङ्गानिव केशरी नास्त्राणि तस्य शास्त्राणि शरीरे प्रभवन्ति च तस्य व्याधि कदाचिन्न दुःखं नास्ति कदाचन। गतिस्तस्यैव सर्वत्र वायुतुल्यः सदा भवेत्। दीर्घायुः कामभोगीशो गुरुभक्ताः सदा भवेत्। अहो कवचमाहात्म्यं पठमानस्य नित्यशः विनापि न योगेन योगीश समतां व्रजेत्। सत्यं सत्यं पुनः सत्यं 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 पुनः पुनः। न शक्नोमि प्रभावं तु कवचस्यास्य वर्णिताम्। कैलासशिखरारूढं भैरवं चन्द्रशेखरं वक्षस्थले समासीना भैरवी परिपृच्छति। भैरव्युवाच देवेश परमेशान लोकानुग्रहकारकः कवचं सूचितं पूर्वं किमर्थं न प्रकाशितं। यदि मे महती प्रीतिः तवास्ति कुलभैरव कवचं कालिका देव्याः कथय स्वानुकम्पया। भैरवोवाच अप्रकाश्यमिदं देवी नरलोके विशेषतः लक्षवारं वारितासि स्त्रीस्वभावाद्धि पृच्छसि। भैरव्युवाच सेवका बहवो नाथ कुलधर्मपरायणाः यतस्ते त्यक्तजीवाशा शवोपरिचितोपरि तेषां प्रयोगसिद्ध्यर्थं स्वरक्षार्थविशेषतः पृच्छामि बहुशो देव कथयस्व दयानिधे। भैरवोवाच कथयामि शृणु प्राज्ञे कालिकाकवचं परं गोपनीयं पशोरग्रे स्वयोनिमपरे यथा। अथ विनियोगः। अस्य श्रीदक्षिणकालिकाकवचस्य भैरव ऋषिः, उष्णिक् छन्दः, अद्वैतरूपिणी श्रीदक्षिणकालिका देवता, ह्रीं बीजं, हूं शाक्तिः, क्रीं कीलकं, सर्वार्थसाधनपुरस्सरमन्त्रसिद्धौ विनियोगः। अथ कवचम्। सहस्रारे महापद्मे कर्पूरधवलो गुरुः वामोरुस्थिततच्छक्तिः सदा सर्वत्र रक्षतु। परमेशः पुरः पातु परापरगुरुस्तथा परमेष्ठी गुरुः पातु दिव्यसिद्धिश्च मानवः। महादेवी सदा पातु महादेवः सदावतु त्रिपुरो भैरवः दिव्य रूपधरः सदा। ब्रह्मानन्दः सदा पातु पूर्णदेवः सदावतु चलश्चित्तः सदा पातु पातु चेलाञ्चलश्च पातु माम्। कुमारः क्रोधनश्चैव वरदस्मरदीपनः माया मायावती चैव सिद्धौघाः पातु सर्वदा। विमलो कुशलश्चैव बीजदेवः सुधारकः मीनो गोरक्षकश्चैव भोजदेवः प्रजापतिः। मूलदेवो रतिदेवो विघ्नेश्वरहुताशानः सन्तोषः समयानन्दः पातु मान्मनवा सदा। सन्तोषः समयानन्दः पातु मां मनवा सदा। सर्वेऽप्यानन्दनाथान्तः अम्बान्तां मातरः क्रमात् गणनाथः सदा पातु भैरवः पातु मां सदा। बटुको नः सदा पातु दुर्गा मां परिरक्षतु शिरसः पादपर्यन्तं पातु मां घोरदक्षिणा। तथा शिरसि मां काली यदि मूले च रक्षतु सम्पूर्णविद्यया देवी सदा सर्वत्र रक्षतु। क्रीं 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 वदने पातु हृदि हूं हूं सदावतु ह्नीं ह्नीं पातु सदा घोर दक्षिणे कालिके हृदि। क्रीं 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 पातु मे पूर्वे हूं हूं दक्षे सदावतु ह्नीं ह्नीं मां पश्चिमे पातु हूं हूं पातु सदोत्तरे। पृष्ठे पातु सदा स्वाहा मूला सर्वत्र रक्षतु षडङ्गे युवती पातु षडङ्गेषु सदैव मां। मन्त्रराजः सदा पातु ऊर्ध्वाधो दिग्विदिक्स्थितः चक्रराजे स्थिताश्चापि देवताः परिपान्तु माम्। उग्रा उग्रप्रभा दीप्ता पातु पूर्वे त्रिकोणके नीलाघनावलाका च तथा परत्रिकोणके। मात्रा मुद्रा मिता चैव तथा मध्यत्रिकोणके काली कपालिनी कुल्ला कुरुकुल्ला विरोधिनी। बहिष्षट्कोणके पान्तु विप्रचित्ता तथा प्रिये सर्वाश्यामाः खड्गधरा वामहस्तेन तर्जनीः। ब्राह्मी पूर्वदले पातु नारायणि तथाग्निके माहेश्वरी दक्षदले चामुण्डा रक्षसेऽवतु। कौमारी पश्चिचे पातु। वायव्ये चापराजिता। वाराही चोत्तरे पातु नारासिंही शिवेऽवतु। ऐं ह्रीं असिताङ्गपूर्वभैरवः परिरक्षतु। ऐं ह्रीं रुरुश्चाजिनकोणे। ऐं ह्रीं चण्डस्तु दक्षिणे। ऐं ह्रीं क्रोधो नैऋते व्यात्। ऐं ह्रीं उन्मत्तकस्तथा पश्चिमे पातु। ऐं ह्रीं मा कपाली वायुकोणके। ऐं ह्रीं भीषणाख्यश्च उत्तरेऽवतु भैरवः। ऐं ह्रीं संहार ऐशान्यां मातॄणाम् अङ्क्या शिवः। ऐं हेतुको वटुकः पूर्वदले पातु सदैव माम्। ऐं त्रिपुरान्तको वटुकः आग्नेय्यां सर्वदावतु। ऐं वह्निवेतालो वटुको दक्षिणे मामा सदावतु। ऐं अग्निजिह्ववटुको व्यात् नैऋत्यां पश्चिमे तथा। ऐं कालवटुकः पातु ऐं करालवटुकस्तथा वायव्याम् ऐं एकः पातु उत्तरे वटुकोऽवतु। ऐं भीमवटुकः पातु ऐशान्यां दिशि मां सदा। ऐं ह्रीं ह्रीं हूं फट् स्वाहान्ताश्चतुष्षष्टि। ऐं ह्रीं ह्रीं हूं फट् स्वाहान्ताश्चतुष्षष्टि च मातरः। ऊर्ध्वाधो दक्षवामागे पृष्ठदेशे तु पातु माम्। ऐं हूं सिंहव्याघ्रमुखी पूर्वे मां परिरक्षतु। ऐं कां कीं सर्पमुखी अग्निकोणे सदावतु। ऐं मां मृगमेषमुखी दक्षिणे मां सदावतु। ऐं चौं चौं गजराजमुखी नैऋत्यां मां सदावतु। ऐं में में विडालमुखी पश्चिमे पातु मां सदा। ऐं खों खों क्रोष्टुमुखी वायुकोणे सदावतु। ऐं हां हां ह्रस्वदीर्घमुखी लम्बोदरमहोदरी पातु मामुत्तरे कोणे। ऐं ह्रीं ह्रीं शिवकोणके। ह्रस्वजङ्घतालजङ्घप्रलम्भौष्टी सदावतु। एताश्मशानवासिन्यौ भीषणा विकृताननाः पातु मां सर्वदा देव्यः साधकाभीष्टपूरिकाः। इन्द्रो मां पूर्वतो रक्षेत् आग्नेय्यामग्निदेवता। दक्षे यमः सदा पातु नैऋत्यां नैऋतिश्च मां। वरुणोऽवतु मां पश्चात् वायुर्मां वायवेऽवतु। कुबेरश्चोत्तरे पायात् ऐशान्यां तु सदा शिवः। ऊर्ध्वब्रह्मा सदा पातु अधश्चानन्तदेवता। पूर्वादिदिक्स्थिताः पान्तु वज्राद्याश्चायुधाश्च मां। कालिका पातु शिरसि हृदये कालिकावतु। आधारे कालिका पातु पादयोः कालिकावतु। दिक्षु मा कालिका पातु विदिक्षु कालिकावतु। ऊर्ध्वमे कालिका पातु अधश्च कालिकावतु। चर्मासूडमांसमेदास्थि मज्जा शुक्राणि मेवतु। इन्द्रियाणि मनश्चैव देहं सिद्धिं च मेवतु। आकेशात् पादपर्यन्तं कालिका मे सदावतु। वियति कालिका पातु पथिना कालिकावतु। शयने कालिका पातु सर्वकार्येषु कालिका। पुत्रान् मे कालिका पातु, धनं मे पातु कालिका। यत्र मे संशयाविष्टाः ता नश्यन्तु शिवाज्ञया। इतीदं कवचं देवी ब्रह्मलोकेऽपि दुर्लभं। तव प्रीत्या मया ख्यातं गोपनीयं स्वयोनिवत्। तव नाम्नि स्मृते देवी सर्वज्ञं च फलं लभेत्। सर्वपापक्षयं यान्ति वाञ्छा सर्वत्र सिद्ध्यति। नाम्ना शतगुणं स्तोत्रं ध्यानं तस्मात् शताधिकं। तस्मात् शताधिको मन्त्रः कवचं तच्छताधिकं। शुचिः समाहितो भूत्वा भक्तिं श्रद्धा समन्वितः। संस्थाप्य वामभागे तु शक्तितं स्वामिपरायणं। रक्तवस्त्रपरिघानां शिवमन्त्रधरां शुभां। या शक्तिः सा महादेवी हररूपश्च साधकः। अन्योन्यचिन्तयेद्देवी देवत्वम् उपजायते। शक्तियुक्तो यजेद्देवीं चक्रे वा मनसापि वा। भोगैश्च मधुपर्काद्यैस्ताम्बूलैश्च सुवासितैः। ततस्तु कवचं दिव्यं पठदेकमनाः प्रिये। तस्य सर्वार्थसिद्ध्यस्य अन्नात्र कार्या विचारणा। इदं रहस्यं परमं परं स्वस्त्ययनं महत। या सकृत्तु पठद्देवी कवचं देवदुर्लभं। सर्वयज्ञफलं तस्य भवेदेव न संशयः। सङ्ग्रामे च जयेच्छत्रून् मातङ्गानिव केशरी। नास्त्राणि तस्य शास्त्राणि शरीरे प्रभवन्ति च। तस्य व्याधि कदाचिन्न दुःखं नास्ति कदाचन। गतिस्तस्यैव सर्वत्र वायुतुल्यः सदा भवेत्। दीर्घायुः कामभोगीशो गुरुभक्ताः सदा भवेत्। अहो कवचमाहात्म्यं पठमानस्य नित्यशः। विनापि न योगेन योगीश समतां व्रजेत्। सत्यं सत्यं पुनः सत्यं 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 पुनः पुनः। न शक्नोमि प्रभावं तु कवचस्यास्य वर्णिताम्। कैलासशिखरारूढं भैरवं चन्द्रशेखरं। वक्षस्थले समासीना भैरवी परिपृच्छति। भैरव्युवाच देवेश परमेशान लोकानुग्रहकारकः। कवचं सूचितं पूर्वं किमर्थं न प्रकाशितं। यदि मे महती प्रीतिः तवास्ति कुलभैरव। कवचं कालिका देव्याः कथय स्वानुकम्पया। भैरवोवाच अप्रकाश्यमिदं देवी नरलोके विशेषतः। लक्षवारं वारितासि स्त्रीस्वभावाद्धि पृच्छसि। भैरव्युवाच सेवका बहवो नाथ कुलधर्मपरायणाः। यतस्ते त्यक्तजीवाशा शवोपरिचितोपरि। तेषां प्रयोगसिद्ध्यर्थं स्वरक्षार्थविशेषतः। पृच्छामि बहुशो देव कथय स्वदयानिधे। भैरवोवाच कथयामि शृणु प्राज्ञे कालिका कवचं परं। गोपनीयं पशोरग्रे स्वयोनिमपरे यथा। अथ विनियोगः। अस्य श्रीदक्षिणकालिकाकवचस्य भैरव ऋषिः, उष्णिक् छन्दः, अद्वैतरूपिणी श्रीदक्षिणकालिका देवता, ह्रीं बीजं, हूं शाक्तिः, क्रीं कीलकं, सर्वार्थसाधनपुरस्सरमन्त्रसिद्धौ विनियोगः। अथ कवचम्। सहस्रारे महापद्मे कर्पूरधवलो गुरुः वामोरुस्थिततच्छक्तिः सदा सर्वत्र रक्षतु। परमेशः पुरः पातु परापरगुरुस्तथा परमेष्ठी गुरुः पातु दिव्यसिद्धिश्च मानवः। महादेवी सदा पातु महादेवः सदावतु त्रिपुरो भैरवः दिव्य रूपधरः सदा। ब्रह्मानन्दः सदा पातु पूर्णदेवः सदावतु चलश्चित्तः सदा पातु पातु चेलाञ्चलश्च पातु माम्। कुमारः क्रोधनश्चैव वरदस्मरदीपनः माया मायावती चैव सिद्धौघाः पातु सर्वदा। विमलो कुशलश्चैव बीजदेवः सुधारकः मीनो गोरक्षकश्चैव भोजदेवः प्रजापतिः। मूलदेवो रतिदेवो विघ्नेश्वरहुताशानः सन्तोषः समयानन्दः पातु मान्मनवा सदा। सन्तोषः समयानन्दः पातु मां मनवा सदा। सर्वेऽप्यानन्दनाथान्तः अम्बान्तां मातरः क्रमात् गणनाथः सदा पातु भैरवः पातु मां सदा। बटुको नः सदा पातु दुर्गा मां परिरक्षतु शिरसः पादपर्यन्तं पातु मां घोरदक्षिणा। तथा शिरसि मां काली यदि मूले च रक्षतु सम्पूर्णविद्यया देवी सदा सर्वत्र रक्षतु। क्रीं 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 वदने पातु हृदि हूं हूं सदावतु ह्नीं ह्नीं पातु सदा घोर दक्षिणे कालिके हृदि। क्रीं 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 पातु मे पूर्वे हूं हूं दक्षे सदावतु ह्नीं ह्नीं मां पश्चिमे पातु हूं हूं पातु सदोत्तरे। पृष्ठे पातु सदा स्वाहा मूला सर्वत्र रक्षतु षडङ्गे युवती पातु षडङ्गेषु सदैव मां। मन्त्रराजः सदा पातु ऊर्ध्वाधो दिग्विदिक्स्थितः चक्रराजे स्थिताश्चापि देवताः परिपान्तु माम्। उग्रा उग्रप्रभा दीप्ता पातु पूर्वे त्रिकोणके नीलाघनावलाका च तथा परत्रिकोणके। मात्रा मुद्रा मिता चैव तथा मध्यत्रिकोणके काली कपालिनी कुल्ला कुरुकुल्ला विरोधिनी। बहिषट्कोणके पान्तु विप्रचित्ता तथा प्रिये सर्वाश्यामाः खड्गधरा वामहस्तेन तर्जनीः। ब्राह्मी पूर्वदले पातु नारायणि तथाग्निके माहेश्वरी दक्षदले चामुण्डा रक्षसेऽवतु। कौमारी पश्चिचे पातु वायव्ये चापराजिता वाराही चोत्तरे पातु नारासिंही शिवेऽवतु। ऐं ह्रीं असिताङ्गपूर्वभैरवः परिरक्षतु। ऐं ह्रीं रुरुश्चाजिनकोणे ऐं ह्रीं चण्डस्तु दक्षिणे ऐं ह्रीं क्रोधो नैऋतेव्यात् ऐं ह्रीं उन्मत्तकस्तथा पश्चिमे पातु। ऐं ह्रीं मा कपाली वायुकोणके ऐं ह्रीं भीषणाख्यश्च उत्तरेऽवतु भैरवः। ऐं ह्रीं संहार ऐशान्यां मातॄणाम् अङ्क्या शिवः। ऐं हेतुको वटुकः पूर्वदले पातु सदैव माम्। ऐं त्रिपुरान्तको वटुकः आग्नेयां सर्वदावतु। ऐं वह्निवेतालो वटुको दक्षिणे मामा सदावतु। ऐं अग्निजिह्ववटुको व्यात् नैऋत्यां पश्चिमे तथा। ऐं कालवटुकः पातु ऐं करालवटुकस्तथा। वायव्याम् ऐं एकः पातु उत्तरे वटुकोऽवतु। ऐं भीमवटुकः पातु ऐशान्यां दिशि मां सदा। ऐं ह्रीं ह्नीं हूं फट् स्वाहान्ताश्चतुष्षष्टि। ऐं ह्रीं ह्नीं हूं फट् स्वाहान्ताश्चतुष्षष्टि च मातरः। ऊर्ध्वाधो दक्षवामागे पृष्ठदेशे तु पातु माम्। ऐं हूं सिंहव्याघ्रमुखी पूर्वे मां परिरक्षतु। ऐं कां कीं सर्पमुखी अग्निकोणे सदावतु। ऐं मां मृगमेषमुखी दक्षिणे मां सदावतु। ऐं चौं चौं गजराजमुखी नैऋत्यां मां सदावतु। ऐं में में विडालमुखी पश्चिमे पातु मां सदा। ऐं खों खों क्रोष्टुमुखी वायुकोणे सदावतु। ऐं हां हां ह्रस्वदीर्घमुखी लम्बोदरमहोदरी पातु मामुत्तरे कोणे। ऐं ह्रीं ह्रीं शिवकोणके। ह्रस्वजङ्घतालजङ्घप्रलम्भौष्टी सदावतु। एताश्मशानवासिन्यौ भीषणा विकृताननाः पातु मां सर्वदा देव्यः साधकाभीष्टपूरिकाः। इन्द्रो मां पूर्वतो रक्षेत् आग्नेयामग्निदेवता। दक्षे यमः सदा पातु नैऋत्यां नैऋतिश्च मां। वरुणोऽवतु मां पश्चात् वायुर्मां वायवेवतु। कुबेरश्चोत्तरे पायात् ऐशान्यां तु सदा शिवः। ऊर्ध्वब्रह्मा सदा पातु अधश्चानन्तदेवता। पूर्वादिदिक्स्थिताः पान्तु वज्राद्याश्चायुधाश्च मां। कालिका पातु शिरसि हृदये कालिकावतु। आधारे कालिका पातु पादयोः कालिकावतु। दिक्षु मा कालिका पातु विदिक्षु कालिकावतु। ऊर्ध्वमे कालिका पातु अधश्च कालिकावतु। चर्मासूडमांसमेदास्थि मज्जा शुक्राणि मेवतु। इन्द्रियाणि मनश्चैव देहं सिद्धिं च मेवतु। आकेशात् पादपर्यन्तं कालिका मे सदावतु। वियति कालिका पातु पथिना कालिकावतु। शयने कालिका पातु सर्वकार्येषु कालिका। पुत्रान् मे कालिका पातु धनं मे पातु कालिका। यत्र मे संशयाविष्टाः ता नश्यन्तु शिवाज्ञया। इतीदं कवचं देवी ब्रह्मलोकेऽपि दुर्लभं। तव प्रीत्या मया ख्यातं गोपनीयं स्वयोनिवत्। तव नाम्नि स्मृते देवी सर्वज्ञं च फलं लभेत्। सर्वपापक्षयं यान्ति वाञ्छा सर्वत्र सिद्ध्यति। नाम्ना शतगुणं स्तोत्रं ध्यानं तस्मात् शताधिकं। तस्मात् शताधिको मन्त्रः कवचं तच्छताधिकं। शुचिः समाहितो भूत्वा भक्तिं श्रद्धा समन्वितः। संस्थाप्य वामभागे तु शक्तितं स्वामिपरायणं। रक्तवस्त्रपरिखानां शिवमन्त्रधरां शुभां। या शक्तिः सा महादेवी हररूपश्च साधकः। अन्योन्यचिन्तयेद्देवी देवत्वम् उपजायते। शक्तियुक्तो यजेद्देवीं चक्रे वा मनसापि वा भोगैश्च मधुपर्काद्यैस्ताम्बूलैश्च सुवासितैः। ततस्तु कवचं दिव्यं पठदेकमनाः प्रिये तस्य सर्वार्थसिद्ध्यस्य अन्नात्र कार्या विचारणा। इदं रहस्यं परमं परं स्वस्त्ययनं महत। या सकृत्तु पठद्देवी कवचं देवदुर्लभं सर्वयज्ञफलं तस्य भवेदेव न संशयः। सङ्ग्रामे च जयेच्छत्रून् मातङ्गानिव केशरी। नास्त्राणि तस्य शास्त्राणि शरीरे प्रभवन्ति च तस्य व्याधि कदाचिन्न दुःखं नास्ति कदाचन। गतिस्तस्यैव सर्वत्र वायुतुल्यः सदा भवेत्। दीर्घायुः कामभोगीशो गुरुभक्ताः सदा भवेत्। अहो कवचमाहात्म्यं पठमानस्य नित्यशः विनापि न योगेन योगीश समतां व्रजेत्। सत्यं सत्यं पुनः सत्यं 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 पुनः पुनः। न शक्नोमि प्रभावं तु कवचस्यास्य वर्णिताम्। कैलासशिखरारूढं भैरवं चन्द्रशेखरं वक्षस्थले समासीना भैरवी परिपृच्छति। भैरव्युवाच देवेश परमेशान लोकानुग्रहकारकः कवचं सूचितं पूर्वं किमर्थं न प्रकाशितं। यदि मे महती प्रीतिः तवास्ति कुलभैरव कवचं कालिका देव्याः कथय स्वानुकम्पया। भैरवोवाच अप्रकाश्यमिदं देवी नरलोके विशेषतः लक्षवारं वारितासि स्त्रीस्वभावाद्धिपृच्छसि। भैरव्युवाच सेवका बहवो नाथ कुलधर्मपरायणाः यतस्ते त्यक्तजीवाशा शवोपरिचितोपरि। तेषां प्रयोगसिद्ध्यर्थं स्वरक्षार्थविशेषतः पृच्छामि बहुशो देव कथय स्वदयानिधे। भैरवोवाच कथयामि शृणु प्राज्ञे कालिका कवचं परं गोपनीयं पशोरग्रे स्वयोनिमपरे यथा। अथ विनियोगः। अस्य श्रीदक्षिणकालिकाकवचस्य भैरव ऋषिः उष्णिक् छन्दः अद्वैतरूपिणी श्रीदक्षिणकालिका देवता। ह्रीं बीजं हूं शाक्तिः क्रीं कीलकं सर्वार्थसाधनपुरस्सरमन्त्रसिद्धौ विनियोगः। अथ कवचम्। सहस्रारे महापद्मे कर्पूरधवलो गुरुः वामोरुस्थिततच्छक्तिः सदा सर्वत्र रक्षतु। परमेशः पुरः पातु परापरगुरुस्तथा परमेष्ठी गुरुः पातु दिव्यसिद्धिश्च मानवः। महादेवी सदा पातु महादेवः सदावतु त्रिपुरो भैरवः दिव्य रूपधरः सदा। ब्रह्मानन्दः सदा पातु पूर्णदेवः सदावतु चलश्चित्तः सदा पातु पातु चेलाञ्चलश्च पातु मां। कुमारः क्रोधनश्चैव वरदस्मरदीपनः माया मायावती चैव सिद्धौघाः पातु सर्वदा। विमलो कुशलश्चैव बीजदेवः सुधारकः मीनो गोरक्षकश्चैव भोजदेवः प्रजापतिः। मूलदेवो रतिदेवो विघ्नेश्वरहुताशानः सन्तोषः समयानन्दः पातु मान्मनवा सदा। सन्तोषः समयानन्दः पातु मां मनवा सदा। सर्वेऽप्यानन्दनाथान्तः अम्बान्तां मातरः क्रमात् गणनाथः सदा पातु भैरवः पातु मां सदा। बटुको नः सदा पातु दुर्गा मां परिरक्षतु शिरसः पादपर्यन्तं पातु मां घोरदक्षिणा। तथा शिरसि मां काली ह्यदि मूले च रक्षतु सम्पूर्णविद्यया देवी सदा सर्वत्र रक्षतु। क्रीं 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 वदने पातु हृदि हूं हूं सदावतु ह्नीं ह्नीं पातु सदा घोर दक्षिणे कालिके हृदि। क्रीं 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 पातु मे पूर्वे हूं हूं दक्षे सदावतु ह्नीं ह्नीं मां पश्चिमे पातु हूं हूं पातु सदोत्तरे। पृष्ठे पातु सदा स्वाहा मूला सर्वत्र रक्षतु षडङ्गे युवती पातु षडङ्गेषु सदैव मां। मन्त्रराजः सदा पातु ऊर्ध्वाधो दिग्विदिक्स्थितः चक्रराजे स्थिताश्चापि देवताः परिपान्तु माम्। उग्रा उग्रप्रभा दीप्ता पातु पूर्वे त्रिकोणके नीलाघनावलाका च तथा परत्रिकोणके। मात्रा मुद्रा मिता चैव तथा मध्यत्रिकोणके काली कपालिनी कुल्ला कुरुकुल्ला विरोधिनी। बहिष्षट्कोणके पान्तु विप्रचित्ता तथा प्रिये सर्वाश्यामाः खड्गधरा वामहस्तेन तर्जनीः। ब्राह्मी पूर्वदले पातु नारायणि तथाग्निके माहेश्वरी दक्षदले चामुण्डा रक्षसेऽवतु। कौमारी पश्चिचे पातु वायव्ये चापराजिता वाराही चोत्तरे पातु नारासिंही शिवेऽवतु। ऐं ह्रीं असिताङ्गपूर्वभैरवः परिरक्षतु। ऐं ह्रीं रुरुश्चाजिनकोणे ऐं ह्रीं चण्डस्तु दक्षिणे ऐं ह्रीं क्रोधो नैऋतेऽव्यात् ऐं ह्रीं उन्मत्तकस्तथा पश्चिमे पातु। ऐं ह्रीं मा कपाली वायुकोणके ऐं ह्रीं भीषणाख्यश्च उत्तरेऽवतु भैरवः। ऐं ह्रीं संहार ऐशान्यां मातॄणाम् अङ्क्या शिवः। ऐं हेतुको वटुकः पूर्वदले पातु सदैव माम्। ऐं त्रिपुरान्तको वटुकः आग्नेय्यां सर्वदावतु। ऐं वह्निवेतालो वटुको दक्षिणे मामा सदावतु। ऐं अग्निजिह्ववटुकोऽव्यात् नैऋत्यां पश्चिमे तथा। ऐं कालवटुकः पातु ऐं करालवटुकस्तथा वायव्याम् ऐं एकः पातु उत्तरे वटुकोऽवतु। ऐं भीमवटुकः पातु ऐशान्यां दिशि मां सदा। ऐं ह्रीं ह्नीं हूं फट् स्वाहान्ताश्चतुष्षष्टि। ऐं ह्रीं ह्नीं हूं फट् स्वाहान्ताश्चतुष्षष्टि च मातरः। ऊर्ध्वाधो दक्षवामागे पृष्ठदेशे तु पातु माम्। ऐं हूं सिंहव्याघ्रमुखी पूर्वे मां परिरक्षतु। ऐं कां कीं सर्पमुखी अग्निकोणे सदावतु। ऐं मां मां मृगमेषमुखी दक्षिणे मां सदावतु। ऐं चौं चौं गजराजमुखी नैऋत्यां मां सदावतु। ऐं में में विडालमुखी पश्चिमे पातु मां सदा। ऐं खों खों क्रोष्टुमुखी वायुकोणे सदावतु। ऐं हां हां ह्रस्वदीर्घमुखी लम्बोदरमहोदरी पातु मामुत्तरे कोणे। ऐं ह्रीं ह्रीं शिवकोणके। ह्रस्वजङ्घतालजङ्घप्रलम्भौष्टी सदावतु। एताश्मशानवासिन्यौ भीषणा विकृताननाः पातु मां सर्वदा देव्यः साधकाभीष्टपूरिकाः। इन्द्रो मां पूर्वतो रक्षेत् आग्नेयामग्निदेवता। दक्षे यमः सदा पातु नैऋत्यां नैऋतिश्च मां। वरुणोऽवतु मां पश्चात् वायुर्मां वायवेऽवतु। कुबेरश्चोत्तरे पायात् ऐशान्यां तु सदा शिवः। ऊर्ध्वब्रह्मा सदा पातु अधश्चानन्तदेवता। पूर्वादिदिक्स्थिताः पान्तु वज्राद्याश्चायुधाश्च मां। कालिका पातु शिरसि हृदये कालिकावतु। आधारे कालिका पातु पादयोः कालिकावतु। दिक्षु मा कालिका पातु विदिक्षु कालिकावतु। ऊर्ध्वमे कालिका पातु अधश्च कालिकावतु। चर्मासूडमांसमेदास्थि मज्जा शुक्राणि मेवतु। इन्द्रियाणि मनश्चैव देहं सिद्धिं च मेवतु। आकेशात् पादपर्यन्तं कालिका मे सदावतु। वियति कालिका पातु पथिना कालिकावतु। शयने कालिका पातु सर्वकार्येषु कालिका। पुत्रान् मे कालिका पातु धनं मे पातु कालिका। यत्र मे संशयाविष्टाः ता नश्यन्तु शिवाज्ञया। इतीदं कवचं देवी ब्रह्मलोकेऽपि दुर्लभं। तव प्रीत्या मया ख्यातं गोपनीयं स्वयोनिवत्। तव नाम्नि स्मृते देवी सर्वज्ञं च फलं लभेत्। सर्वपापक्षयं यान्ति वाञ्छा सर्वत्र सिद्ध्यति। नाम्ना शतगुणं स्तोत्रं ध्यानं तस्मात् शताधिकं। तस्मात् शताधिको मन्त्रः कवचं तच्छताधिकं। शुचिः समाहितो भूत्वा भक्तिं श्रद्धा समन्वितः। संस्थाप्य वामभागे तु शक्तितं स्वामिपरायणं। रक्तवस्त्रपरिखानां शिवमन्त्रधरां शुभां। या शक्तिः सा महादेवी हररूपश्च साधकः। अन्योन्यचिन्तयेद्देवी देवत्वम् उपजायते। शक्तियुक्तो यजेद्देवीं चक्रे वा मनसापि वा। भोगैश्च मधुपर्काद्यैस्ताम्बूलैश्च सुवासितैः। ततस्तु कवचं दिव्यं पठदेकमनाः प्रिये। तस्य सर्वार्थसिद्ध्यस्य अन्नात्र कार्या विचारणा। इदं रहस्यं परमं परं स्वस्त्ययनं महत। या सकृत्तु पठद्देवी कवचं देवदुर्लभं। सर्वयज्ञफलं तस्य भवेदेव न संशयः। सङ्ग्रामे च जयेत् शत्रून् मातङ्गानिव केशरी। नास्त्राणि तस्य शास्त्राणि शरीरे प्रभवन्ति च। तस्य व्याधि कदाचिन्न दुःखं नास्ति कदाचन। गतिस्तस्यैव सर्वत्र वायुतुल्यः सदा भवेत्। दीर्घायुः कामभोगीशो गुरुभक्ताः सदा भवेत्। अहो कवचमाहात्म्यं पठमानस्य नित्यशः विनापि न योगेन योगीश समतां व्रजेत्। सत्यं सत्यं पुनः सत्यं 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 पुनः पुनः। न शक्नोमि प्रभावं तु कवचस्यास्य वर्णिताम्। कैलासशिखरारूढं भैरवं चन्द्रशेखरं वक्षस्थले समासीना भैरवी परिपृच्छति। भैरव्युवाच देवेश परमेशान लोकानुग्रहकारकः कवचं सूचितं पूर्वं किमर्थं न प्रकाशितं। यदि मे महती प्रीतिः तवास्ति कुलभैरव कवचं कालिका देव्याः कथय स्वानुकम्पया। भैरवोवाच अप्रकाश्यमिदं देवी नरलोके विशेषतः लक्षवारं वारितासि स्त्रीस्वभावाद्धि पृच्छसि। भैरव्युवाच सेवका बहवो नाथ कुलधर्मपरायणाः यतस्ते त्यक्तजीवाशा शवोपरिचितोपरि। तेषां प्रयोगसिद्ध्यर्थं स्वरक्षार्थविशेषतः पृच्छामि बहुशो देव कथयस्व दयानिधे। भैरवोवाच कथयामि शृणु प्राज्ञे कालिका कवचं परं गोपनीयं पशोरग्रे स्वयोनिमपरे यथा। अथ विनियोगः। अस्य श्रीदक्षिणकालिकाकवचस्य भैरव ऋषिः, उष्णिक् छन्दः, अद्वैतरूपिणी श्रीदक्षिणकालिका देवता, ह्रीं बीजं, हूं शाक्तिः, क्रीं कीलकं, सर्वार्थसाधनपुरस्सरमन्त्रसिद्धौ विनियोगः। अथ कवचम्। सहस्रारे महापद्मे कर्पूरधवलो गुरुः वामोरुस्थिततच्छक्तिः सदा सर्वत्र रक्षतु। परमेशः पुरः पातु परापरगुरुस्तथा परमेष्ठी गुरुः पातु दिव्यसिद्धिश्च मानवः। महादेवी सदा पातु महादेवः सदावतु त्रिपुरो भैरवः दिव्य रूपधरः सदा। ब्रह्मानन्दः सदा पातु पूर्णदेवः सदावतु चलश्चित्तः सदा पातु पातु चेलाञ्चलश्च पातु माम्। कुमारः क्रोधनश्चैव वरदस्मरदीपनः माया मायावती चैव सिद्धौघाः पातु सर्वदा। विमलो कुशलश्चैव बीजदेवः सुधारकः मीनो गोरक्षकश्चैव भोजदेवः प्रजापतिः। मूलदेवो रतिदेवो विघ्नेश्वरहुताशानः सन्तोषः समयानन्दः पातु मान्मनवा सदा। सन्तोषः समयानन्दः पातु मां मनवा सदा। सर्वेऽप्यानन्दनाथान्तः अम्बान्तां मातरः क्रमात् गणनाथः सदा पातु भैरवः पातु मां सदा। बटुको नः सदा पातु दुर्गा मां परिरक्षतु शिरसः पादपर्यन्तं पातु मां घोरदक्षिणा। तथा शिरसि मां काली ह्यदि मूले च रक्षतु। सम्पूर्णविद्यया देवी सदा सर्वत्र रक्षतु। क्रीं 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 वदने पातु, हृदि हूं हूं सदावतु। ह्नीं ह्नीं पातु सदा घोर, दक्षिणे कालिके हृदि। क्रीं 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 पातु मे पूर्वे, हूं हूं दक्षे सदावतु। ह्नीं ह्नीं मां पश्चिमे पातु, हूं हूं पातु सदोत्तरे। पृष्ठे पातु सदा स्वाहा, मूला सर्वत्र रक्षतु। षडङ्गे युवती पातु, षडङ्गेषु सदैव मां। मन्त्रराजः सदा पातु, ऊर्ध्वाधो दिग्विदिक्स्थितः। चक्रराजे स्थिताश्चापि देवताः परिपान्तु माम्। उग्रा उग्रप्रभा दीप्ता पातु पूर्वे त्रिकोणके। नीलाघनावलाका च तथा परत्रिकोणके। मात्रा मुद्रा मिता चैव तथा मध्यत्रिकोणके। काली कपालिनी कुल्ला कुरुकुल्ला विरोधिनी। बहिष्षट्कोणके पान्तु विप्रचित्ता तथा प्रिये। सर्वाश्यामाः खड्गधरा वामहस्तेन तर्जनीः। ब्राह्मी पूर्वदले पातु नारायणि तथाग्निके। माहेश्वरी दक्षदले चामुण्डा रक्षसेऽवतु। कौमारी पश्चिचे पातु वायव्ये चापराजिता। वाराही चोत्तरे पातु नारासिंही शिवेऽवतु। ऐं ह्रीं असिताङ्गपूर्वभैरवः परिरक्षतु। ऐं ह्रीं रुरुश्चाजिनकोणे। ऐं ह्रीं चण्डस्तु दक्षिणे। ऐं ह्रीं क्रोधो नैऋतेऽव्यात्। ऐं ह्रीं उन्मत्तकस्तथा पश्चिमे पातु। ऐं ह्रीं मा कपाली वायुकोणके। ऐं ह्रीं भीषणाख्यश्च उत्तरेऽवतु भैरवः। ऐं ह्रीं संहार ऐशान्यां मातॄणाम् अङ्क्या शिवः। ऐं हेतुको वटुकः पूर्वदले पातु सदैव माम्। ऐं त्रिपुरान्तको वटुकः आग्नेय्यां सर्वदावतु। ऐं वह्निवेतालो वटुको दक्षिणे मामा सदावतु। ऐं अग्निजिह्ववटुकोऽव्यात् नैऋत्यां पश्चिमे तथा। ऐं कालवटुकः पातु ऐं करालवटुकस्तथा। वायव्याम् ऐं एकः पातु उत्तरे वटुकोऽवतु। ऐं भीमवटुकः पातु ऐशान्यां दिशि मां सदा। ऐं ह्रीं ह्नीं हूं फट् स्वाहान्ताश्चतुष्षष्टि। ऐं ह्रीं ह्नीं हूं फट् स्वाहान्ताश्चतुष्षष्टि च मातरः। ऊर्ध्वाधो दक्षवामागे पृष्ठदेशे तु पातु माम्। ऐं हूं सिंहव्याघ्रमुखी पूर्वे मां परिरक्षतु। ऐं कां कीं सर्पमुखी अग्निकोणे सदावतु। ऐं मां मां मृगमेषमुखी दक्षिणे मां सदावतु। ऐं चौं चौं गजराजमुखी नैऋत्यां मां सदावतु। ऐं में में विडालमुखी पश्चिमे पातु मां सदा। ऐं खों खों क्रोष्टुमुखी वायुकोणे सदावतु। ऐं हां हां ह्रस्वदीर्घमुखी लम्बोदरमहोदरी पातु मामुत्तरे कोणे। ऐं ह्रीं ह्रीं शिवकोणके। ह्रस्वजङ्घतालजङ्घप्रलम्भौष्टी सदावतु। एताश्मशानवासिन्यौ भीषणा विकृताननाः। पातु मां सर्वदा देव्यः साधकाभीष्टपूरिकाः। इन्द्रो मां पूर्वतो रक्षेत् आग्नेयामग्निदेवता। दक्षे यमः सदा पातु नैऋत्यां नैऋतिश्च मां। वरुणोऽवतु मां पश्चात् वायुर्मां वायवेऽवतु। कुबेरश्चोत्तरे पायात् ऐशान्यां तु सदाशिवः। ऊर्ध्वब्रह्मा सदा पातु अधश्चानन्तदेवता। पूर्वादिदिक्स्थिताः पान्तु वज्राद्याश्चायुधाश्च मां। कालिका पातु शिरसि हृदये कालिकावतु। आधारे कालिका पातु पादयोः कालिकावतु। दिक्षु मा कालिका पातु विदिक्षु कालिकावतु। ऊर्ध्वमे कालिका पातु अधश्च कालिकावतु। चर्मासूडमांसमेदास्थि मज्जा शुक्राणि मेवतु। इन्द्रियाणि मनश्चैव देहं सिद्धिं च मेवतु। आकेशात् पादपर्यन्तं कालिका मे सदावतु। वियति कालिका पातु पथिना कालिकावतु। शयने कालिका पातु सर्वकार्येषु कालिका। पुत्रान् मे कालिका पातु धनं मे पातु कालिका। यत्र मे संशयाविष्टाः ता नश्यन्तु शिवाज्ञया। इतीदं कवचं देवी ब्रह्मलोकेऽपि दुर्लभं। तव प्रीत्या मया ख्यातं गोपनीयं स्वयोनिवत्। तव नाम्नि स्मृते देवी सर्वज्ञं च फलं लभेत्। सर्वपापक्षयं यान्ति वाञ्छा सर्वत्र सिद्ध्यति। नाम्ना शतगुणं स्तोत्रं ध्यानं तस्मात् शताधिकं। तस्मात् शताधिको मन्त्रः कवचं तच्छताधिकं। शुचिः समाहितो भूत्वा भक्तिं श्रद्धा समन्वितः। संस्थाप्य वामभागे तु शक्तितं स्वामिपरायणं। रक्तवस्त्रपरिखानां शिवमन्त्रधरां शुभां। या शक्तिः सा महादेवी हररूपश्च साधकः। अन्योन्यचिन्तयेद्देवी देवत्वम् उपजायते। शक्तियुक्तो यजेत् देवीं चक्रे वा मनसापि वा। भोगैश्च मधुपर्काद्यैस्ताम्बूलैश्च सुवासितैः। ततस्तु कवचं दिव्यं पठदेकमनाः प्रिये। तस्य सर्वार्थसिद्ध्यस्य अन्नात्र कार्या विचारणा। इदं रहस्यं परमं परं स्वस्त्ययनं महत। या सकृत्तु पठद्देवी कवचं देवदुर्लभं। सर्वयज्ञफलं तस्य भवेदेव न संशयः। सङ्ग्रामे च जयेच्छत्रून् मातङ्गानिव केशरी। नास्त्राणि तस्य शास्त्राणि शरीरे प्रभवन्ति च। तस्य व्याधि कदाचिन्न दुःखं नास्ति कदाचन। गतिस्तस्यैव सर्वत्र वायुतुल्यः सदा भवेत्। दीर्घायुः कामभोगीशो गुरुभक्ताः सदा भवेत्। अहो कवचमाहात्म्यं पठमानस्य नित्यशः। विनापि न योगेन योगीश समतां व्रजेत्। सत्यं सत्यं पुनः सत्यं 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 पुनः पुनः। न शक्नोमि प्रभावं तु कवचस्यास्य वर्णिताम्। अथ श्रीदक्षिणकालिका कवचं सम्पूर्णम्। ॐ तत्सत्।